तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सूत्र संख्या विंशत्यधिक एक विंशत्यधिक एकविंशति। प्रासंगिकं सूत्रं तत्र अस्ति। दीर्घः इति अनुवर्तते। अङ्गस्य इति अङ्गाधिकारे अस्ति। तत्र अग्रसार्वधातुकयोर्दीर्घः इति सूत्रात् दीर्घः इति अनुवर्तते। तत्र अङ्गस्य दीर्घविधायकं सूत्रम्। यदा वयं पूर्वं तु अवर्णस्य ईकारः कृतः, अत्र तु सर्वेषां स्ववर्णः यः वर्णः अङ्गे यः स्वरः भवति तस्य दीर्घः भवति। चौपरे पूर्वस्य दीर्घः स्यात् इति नियमः। चौपरे पूर्वस्य दीर्घः स्यात्। तत्र अवर्णस्य ईकारः भवति इति अस्य चौ इति सूत्रेण वयं पठितवन्तः। चौ च इत्यत्र चौपरे पूर्वस्य दीर्घः स्यात् इति तत्र भवति। तर्हि अवर्णं विहाय इति तत्र अवगन्तव्यम् अस्माभिः। अवर्णः अस्ति चेत् तत्र ईकारः भवति एव। तत्र अस्य चौ इति सूत्रं विशिष्टं सूत्रमस्ति। तर्हि उदाहरणं तत्र अस्ति शुची भवति पटु स्यात् इति उदाहरणद्वयम्। शुची भवति पटु स्यात् इति अस्ति। तत्र शुची भवति इति अशुचिः अशुचिः शुचिः सम्पद्यमानः भवति इत्यर्थः। अशुचिः शुचिः सम्पद्यमानः भवति, पवित्रं भवति इत्यर्थे अशुचिः शुचिः सम्पद्यमानः भवति। इत्यर्थे तत्र किं भवति? शुची भवति इति भवति। तर्हि किं भवति तत्र पश्यामः। प्रक्रिया तु पूर्वोक्तप्रकारेणैव शुचि भवति इति भवति। तत्र चिप् प्रत्ययः भवति। चिप् प्रत्ययः भूत्वा तत्र अस्य तत्र एतेन सूत्रेण किं किं भवति? शुचि अनन्तरं व भवति च्वि इति। शुचि व इति भवति चेत् तस्य दीर्घः भवति, व इत्यस्य लोपः भवति। तर्हि शुचि भवति इति रूपं भवति। पूर्वस्य दीर्घः भवति। शुचि इति ह्रस्वः, तस्य स्थाने दीर्घः भवति। तर्हि शुचि भवति इति तत्र दीर्घः भवति। तदनन्तरं पटुः स्यात् इत्यत्र अस्ति। पटुः स्यात्। अपटुः पटुः भवति इत्यर्थे अपटुः पटुः सम्पद्यमानः स्यात्। अपटुः पटुः सम्पद्यमानः स्यात् इत्यर्थे पटु स्यात् इति रूपं भवति। पटु स्यात्। पटु इति भवति चिप्रत्ययः।
चिप्रत्यये तत्र पटु व इति भवति, चिप्रत्यये परे दीर्घः भवति, पटु इति दीर्घः भवति, वेरप्रत्ययस्य इति वकारस्य लोपः भवति, पटु इति पटु स्यात् इति। केचन वदन्ति अव्ययस्य दीर्घत्वं न इति केचन वदन्ति। यत्र अव्ययः भवति, अव्ययशब्दः भवति चेत् तत्र दीर्घं न भवति। यदा तत्र स्वस्ति स्यात् इत्यादि तत्र उदाहरणानि दत्तानि सन्ति। तत्र दीर्घः न भवति इति केषाञ्चित् आचार्याणां मतम्। यदि पूर्वं तत्र दीर्घः अव्ययशब्दः भवति तर्हि, परन्तु आचार्यः वदति, आचार्यस्य कथनम् अस्ति, तन्निर्मूलं, तन्नास्ति, तथा न अङ्गीकुर्वन्ति। अर्थात् एतत् सिद्धान्तकौमुदीकारस्य मते तु तथा नास्ति। तेन स्वस्ति स्यात् इति उदाहरणं भवति। स्वस्ति स्यात् इति उदाहरणे यदा स्वस्ति इति अव्ययमस्ति, स्वस्ति इति अव्ययमस्ति इति तत्र तर्हि कथं स्वस्ति स्यात् इति प्रयोगः भवति इति प्रश्नः अस्ति। स्वस्ति स्यात् इति कथं प्रयोगः? तत्र दीर्घः नास्ति, तत्र दीर्घः नास्ति इति कृत्वा अव्ययस्य दीर्घत्वं न इति वक्तव्यं न, तथा न चिन्तनीयम्। स्वस्ति स्यात् इत्यत्र दीर्घः नास्ति, तत् सत्यं, परन्तु तत्र एतेन कारणेन न, अव्ययस्य दीर्घत्वं न इति कारणेन न, तत्र स्वस्ति स्यात् इत्यत्र तु महाविभाषया च्वेः अभावात् सिद्धं। महाविभाषा तु अस्ति, चिप्रत्ययः विकल्पेन भवति, तेन कारणेन चिप्रत्ययः विकल्पेन भवति इति कृत्वा तत्र चिप्रत्ययपक्षे दीर्घत्वं भवति, शुचिः भवति, चिप्रत्यय अभावपक्षे स्वस्ति स्यात् इति ह्रस्वरूपं भवति इति आचार्यस्य मतम्। तर्हि तस्य प्रश्नः, तर्हि स्वस्ति स्यात् इति तु अस्ति एव, तर्हि एवं चेत् भवान् एवं वदति महाविभाषया भवति इति चेत् स्वस्ति स्यात् इत्यपि भवत्येव इति पूर्वपक्षं भवत्येव, तर्हि तद् इष्टापत्ति, चिन्ता नास्ति, तदेव आचार्यस्य पक्षः। पश्यतु, तत्र स्वस्ति स्यात् इत्यपि पक्षे स्यात् इति चेत् अस्तु, चिन्ता नास्ति, भवतु नाम तथा इष्टापत्ति इति चेदस्तु इत्युक्ते तत्र इष्टापत्ति अस्ति। यदि एवं चिप् प्राप्य स्वस्ति स्यात् इति रूपप्राप्तिः भवति तर्हि इष्टापत्ति अस्ति, प्राप्तुं। यदि नैष्यते तर्हि अनभिधानात् चिरेव न उत्पद्यत इत्यस्तु। यदि नैष्यते, यदि न भवति, तथा न भवति चेत् तर्हि अनभिधानात्, तस्य अभिधानं नास्ति इति कृत्वा चिरेव न उत्पद्यत इत्यस्तु इति। अर्थात् तत्र यदि नैष्यते चेत् इति तत्र अर्थात् शिष्टाङ्गीकारः नास्ति, शिष्टानाम् अङ्गीकारः नास्ति, तथा प्रयोगः न दृश्यते, तेन कारणेन यदि नैष्यते तर्हि अनभिधानात् चिरेव न उत्पद्यते इत्यस्तु। अर्थात् यदि भवन्तः तथा इच्छन्ति चेत् अत्र चिरेव न भवति इति भवतु, चिन्ता नास्ति, उभयतापि चिन्ता नास्ति इति आचार्यस्य मतम्। तत्र कुत्रचित् शिष्टानाम् अङ्गीकारः नास्ति स्वस्ति स्यात् इति पक्षे, तेन कारणेन एषा चर्चा कृता। उभयतापि रूपाणि भवन्ति इति सिद्धान्तकौमुदीकारस्य तत्र पक्षः। तत्र तावदेव अधिकविवरणं किमपि न दत्तमस्ति। ननु शिष्ट अनङ्गीकारात् कथं दीर्घपाठादरः इत्यतः शिष्टाङ्गीकारात् कथं शिष्टपाठस्य आदरः करणीयः, कथं तत् स्वीकर्तव्यं चेत् यदि नैष्यते चेत् तस्य उत्तरमस्ति एतद्, यदि नैष्यते तर्हि अनभिधानात्, तथा प्रयोगाभावात् अनभिधानात् चिरेव न उत्पद्यते इत्यस्तु, तथा भवतु इति। ह्रीङ्कृतः इति तत्र मात्रीकरोति इति तत्र एकः विषयः, मात्रीकरोति इत्यत्र किमस्ति, अमाता माता सम्पद्यते, अमाता माता सम्पद्यते इत्यर्थे अमाता माता सम्पद्यते इत्यर्थे किं भवति, मातृशब्दः, मातृशब्दस्य तत्र किं भवति, रीङ्कृतः इति तत्र अमाता मातृ ऋकारस्य स्थाने रीङ् आदेशः भवति।
मात्री करोति इति मातृ इति शब्दः री इति भवति, अर्थात् ऋकारस्य स्थाने रीङ् आदेशः भवति। तर्हि मात् ऋकारस्य स्थाने री भवति चेत् मात्री इति भवति। रीङ् इति सूत्रेण री आदेशः भवति। तर्हि मात्री करोति इति प्रयोगः भवति। मातृ करोति, ऋकारस्य स्थाने री, मात्री करोति इति रूपसिद्धिः भवति। तदनन्तरम् अग्रिमं सूत्रम् अरुर्मनश्चक्षुश्चेतो रहो रजसां लोपश्च इति अग्रिमं सूत्रम्। अरुर्मनश्चक्षुश्चेतो रहो रजसां लोपश्च इति। अरुस्, मनस्, चक्षुस्, चेतस्, रहस्, रजस् इत्यादि तत्र येषां लोपः स्यात् च्विच्, एतेभ्यः शब्देभ्यः च्विप् प्रत्ययः भवति, तत्र सकारस्य अन्तिमवर्णस्य लोपः भवति। येषां लोपः स्यात् इति अलोन्त्यस्य इति नियमानुसारं परिभाषया अन्त्यस्य वर्णस्य लोपः भवति। येषां लोपः स्यात् च्वि प्रत्ययश्च इति एकैकं पश्यामः। अरुस्, तत्र सूत्रार्थे किमपि नास्ति, तत्र किमपि विशेषतया वक्तव्यं तत्र किमपि नास्ति। किमस्ति तत्र कृभ्वस्ति योगे सम्पद्य कर्तरि च्विः इति अनुवर्तनमस्ति। अत्र कृभ्वस्ति योगे सम्पद्य कर्तरि च्विः इति अनुवर्तते। अन्य सर्वं यथा पूर्वं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकं यथा पूर्वं भवति। चौपरे पूर्वस्य दीर्घ, क्षम्यताम्, अरुस् येषां लोपः स्यात् च्विः च। तत्र एकैकम् उदाहरणं पश्यामः वयं। तत्र प्रथममस्ति किमस्ति, अनरुः, अरुः करोति इति अस्ति। प्रथमम् उदाहरणं कथमस्ति, अनरुः अरुः सम्पद्यते तत् करोति इत्यर्थः। तत्र अरुस् इत्युक्ते तत्र किमपि अहमपि तस्मिन् विषये अधिकम् अरुस् इति शब्दस्य किमपि किं वदामः, अत्र अहं दृष्टवान् पुस्तके किमपि धाव् इति शब्दः दत्तः अस्ति हिन्दी भाषायाम्। अस्तु नाम तदनन्तरम् अमरकोशे पश्यामि। धावति वा? धाव इत्युक्ते किमस्ति? हिन्दी भाषायां धाव् इत्युक्ते किम् अस्ति? भाव इति धा, अहं न जानामि। अहमपि न जानामि। अस्तु, अनन्तरं पश्यामः, अमरकोशे पश्यामः इदानीम्। अस्तु, किमपि भवतु, तत्र रूपसिद्धिं पश्यामः। अरुस् इति शब्दः अस्ति, च्विप् प्रत्ययः भवति। अरुस् अनन्तरं च्विप् प्रत्ययः। अरुस् च्विप् प्रत्ययः भवति चेत् सकारस्य अन्तिमवर्णस्य लोपः अपि भवति। तर्हि अरु व इति भवति। अरु व, अरु व इति स्थिते अरुस् इति भवति सकारस्य लोपः। च्वि तु सर्वापहारः, च्वि प्रत्ययः तु सर्वापहारः, सर्वापहारः भवति इति कृत्वा अरु करोति। चौच इति सूत्रेण तत्र दीर्घः अरु करोति इति रूपं भवति। अरु करोति इति रूपं भवति, दीर्घः भवति अरु इत्यस्य। अनुन्मनाम् उन्मनाः सम्पद्यते तं करोति। अनुन्मना उन्मनाः सम्पद्यते तत् करोति। उदासः भवति इति यथा अनुन्मनः, उन्मनः इति उदासः। पूर्वम् उत्साही आसीत्, तम् उदास उन्मनं करोति इति। उन्मनः इति यस्य
उदासीनभावः यस्य भवति तादृशः उन्मनाः इत्युच्यते। अनुन्मनाः उन्मनाः सम्पद्यते करोति इति उन्मनस् इति शब्दः। उन्मनस् इति शब्दः, उन्मनस् शब्दात् एवमेव अन्य सर्वम् एवमेव करणीयम्। उन्मनस्, उन्मनस् शब्दात् तत्र किं भवति? उन्मनस् इति शब्दः तत्र उन्मनस् च्वी, तत्र अकारान्त शब्दः अस्ति, तत्र अकारः अस्ति खलु, उन्मन इति अस्ति। तेन कारणेन अस्य चौ इति सूत्रेण ईकारः भवति। तत्र ह्यः वयं पठितवन्तः, अस्य चौ इति सूत्रेण ईकारः भवति। तेन किं भवति? उन्मनी इति भवति। उन्मनी स्यात्। यत्र अन्तिमवर्णः अकारः भवति तत्र ईत्वं भवति, अन्यत्र सर्वत्र यः स्वरः भवति तस्यैव दीर्घः भवति। यदा अरु इत्यत्र उकारः, तस्मात् तत्र तस्य दीर्घः जातः अरु। उच्चक्षुः करोति इति, अनुच्चक्षुः उच्चक्षुः करोति, नेत्रे उपरि करोति इत्यर्थः। एवम् उपरि दृष्टो पश्यति इति तत्र अनुच्चक्षुः उच्चक्षुः सम्पद्यते। अनुच्चक्षुः उच्चक्षुः क्रियते इत्यर्थे तत्र किं भवति? तत्र चक्षु इति शब्दः, उच्चक्षु इति शब्दः, उच्चक्षु च्वी, च्वीतस्य लोपः, सकारस्य लोपः, तदनन्तरं पुनः उच्चक्षु करोति इति दीर्घः भवति। चौच उच्चेति करोति, उच्चेति करोति इति अग्रिमः शब्दः। एवमेव उदासः एव उच्चेति करोति। अनुच्छेदाः उच्चेदाः सम्पद्यन्ते तं करोति। बालमनोरमायाम् अस्ति सर्वम्। अनुच्छेदाः उच्चेदाः सम्पद्यते, पश्यतु, अनुच्छेदाः उच्चेदाः सम्पद्यते तं करोति। चौ अन्त्यलोपः ईत्वं च विरही करोति। विरहः विरही करोति इति शब्दः किमस्ति? अविरहः विरहः सम्पद्यते तं करोति इति। विरह शब्दस्य व्युत्पत्तिः अस्ति। रहः नाम विजनप्रदेशः, विशिष्टं रहः विरहः। यदा विरहः इति वदति खलु, विरह दुःखम् इत्यादिकं वदति खलु, तत्र तस्य शब्दस्य व्युत्पत्तिः एवं भवति। रहः नाम विजनप्रदेशः, अतः कोऽपि नास्ति, एकः भवति। विशिष्टं रहः विरहः। सर्वे भवन्ति चेदपि कोऽपि नास्ति इति भावना। यदि स्वकीयस्य कस्यापि अभावः, दूरगमनम् इत्यादि यदा भवति तदा विरहः इत्युच्यते। अविरहः विरहः सम्पद्यते इति तं करोति इत्यर्थे तत्र अस्य चौ भवति, कारण अकारान्तशब्दः अन्त्यलोपे अस्य चौ तत् दृष्ट्वा करणीयं भवति अस्माभिः। यत्र अकारान्तशब्दः भवति चेत् तावत्पर्यन्तम् अस्ति। विभाषा साति कार्ष्ण्ये इति अग्रिमं सूत्रम्। विभाषा साति कार्ष्ण्ये, सात् साति इति प्रत्ययः विधीयते कार्ष्ण्ये अर्थे। कार्ष्ण्ये इति पूर्णं सम्पूर्णम् इत्यर्थे। विकल्पेन तत्र कृभ्वस्ति योगे सम्पद्य कर्तरि च्वी इति, कृभ्वस्ति योगे सम्पद्य कर्तरि इति अनुवर्तते। साकल्यार्थे, कार्ष्ण्यं कार्ष्ण्ये इत्युक्ते साकल्ये इत्यर्थः। साकल्ये गम्यमाने तत्र एवमस्ति, सम्पद्यते इति क्रिया सह
वर्तमानप्रातिपदिका कृ भू अस्ति इत्येतेषां योगे साकल्ये अर्थे गम्यमाने विकल्पेन साति इति प्रत्ययः भवति। च्वि इत्यस्य तथा भवति। तथा साकल्येन तत्र किं भवति? साकल्येन अर्थे साति इति प्रत्ययः भवति वैकल्पिकम्, अन्यथा तत्र पक्षे चि प्रत्ययः भवति। पक्षे चि प्रत्ययः भवति इति। चि विषये सातिर्वा स्यात् साकल्ये अर्थे इति सूत्रार्थः। चि विषयः इत्युक्ते कृभ्वस्ति योगे सम्पद्यमानकर्तरि इति अर्थः। यत्र कुत्रापि चि विषयः इति दृश्यते तदा अस्माभिः किं स्मर्तव्यम्? एतदेव स्मर्तव्यं, कृभ्वस्ति योगे सम्पद्यकर्तरि इति स्मर्तव्यं। चि विषये इत्युक्ते चि विषये इत्युक्ते तदेव, अर्थात् कृभ्वस्ति योगे सम्पद्यमाने कर्तरि सातिः वा स्यात्। साति इति प्रत्ययः भवति साकल्ये अर्थे, यत्र सम्पूर्णता साकल्यमर्थं यत्र दर्शयति तत्र इत्यर्थः। यदा वयं तत्र अग्रे पश्यामः वयम् उदाहरणं, तत्र कृष्णं शस्त्रम् अग्निः सम्पद्यते इति यदा वयं पश्यतु, अग्निसात् भवति इत्यादि उदाहरणानि वयं जानीमः। अग्निसात् अभवत् इति वयं वदामः, अग्निसात् अभवत्, पूर्णम् अग्निर्मध्ये गतम् इति एतादृशप्रयोगाः भवन्ति। अग्नि भवति इत्यादि प्रयोगाः भवन्ति सात् इति। परन्तु तत्पूर्वम्, उदाहरणात् पूर्वं तत्र कश्चन नियमः अस्ति। एक अष्टमाध्यायस्य षत्वप्रकरणस्य कश्चन मूर्धन्यादेशविषये वदति, सात् पदाद्योः इति। सस्य षत्वं न स्यात्, सस्य षत्वं न स्यात्। तत्र किं भवति? अग्निसात् इत्यादि भवति, तत्र सकारस्य स्थाने तत्र इणः शीध्वम् इति अस्ति खलु, तत्र षकारः भवितुम् अर्हति। सकारस्य स्थाने षत्वं मूर्धन्यादेशः भवितुम् अर्हति। अग्निसात् इति अग्निशात् भवितुम् अर्हति। तस्य निषेधार्थम् इदं सूत्रं सस्य षत्वं न स्यात्। सस्य षत्वं न स्यात्। इण्कोः इति अत्र अनुवृत्तिः अस्ति। सहेः साडः सः इति सूत्रात् सः इति अनुवर्तते। इण्कोः इति सूत्रम् अनुवर्तते। अपतान्तस्य मूर्धन्यः तत्र इण् तथा कवर्गाद् उत्तरस्य सात् इत्यस्य आदिम सकारस्य मूर्धन्यादेशः न भवति इत्यर्थः। तदेव सस्य षत्वं न स्यात्। सकारस्य षत्वं न स्यात्। वयं जानीमः इण् कवर्गाभ्यां परस्य सकारस्य षत्वं भवति इति। तर्हि तस्य निषेधः क्रियते अत्र, सस्य षत्वं न स्यात् इति। आदेशप्रत्ययोः इति सूत्रेण अत्र सकारस्य षत्वं भवितुम् अर्हति। तस्य षत्वस्य किं करोति? अत्र निषेधः क्रियते। तेन अग्निसात् इत्येव भवति। तत्र एवमस्ति, अनग्निः अग्निं करोति। अनग्निः अग्निं करोति। तदेव तत्र कृष्णं शस्त्रम् अग्निः सम्पद्यते इति अस्ति। कृष्णं शस्त्रं, यदा पूर्वम् अग्निः, यदा वयं पश्यामः न, लोहपिण्डादिकम् अग्नौ स्थापयामः, लोहपिण्डादिकम् अग्नौ स्थापयामः, तर्हि किं भवति? अग्निः भवति तत्। यदा वयं लोहकारस्य तत्र गत्वा पश्यामः, सः किमपि अयः पिण्डं तत्र स्थापयति, तर्हि सः तद्
तद् अग्निः इव भवति खलु, अग्निः इव दृश्यते खलु यदा अन्तः निष्कासयति। तर्हि एवमस्ति, अनग्निः अग्निं करोति इत्यर्थे अग्निशब्दात् सात्, अनग्निः अग्निः भवति इत्यर्थे अग्निः सम्पद्यते, तं करोति इत्यर्थे अग्निशब्दात् सात्, अग्निसात् आदेशप्रत्ययोः इति तत्र सकारस्य स्थाने षकारः भवितुमर्हति, परन्तु तस्य निषेधः क्रियते सात् पदाद्योः इति सूत्रेण। पदादौ यः सात् अन्तर्गत सकारस्य लोपः न भवति, सारी मूर्धन्यादेशः न भवति। सात् तथा पदादि इति उभयत्र अस्ति। अस्माकं तु अत्र सात् इति स्वीकर्तव्यं, सात् इत्यस्य सकारस्य मूर्धन्यादेशः न भवति। तर्हि अग्निसात् इति एव भवति, अग्निशात् इति न भवति। अग्निशात् इति प्रयोगः अग्निसात् इति भवति, अग्निसात् भवति इति। एवं तत्र च्वी भवति चेत् पाक्षिकनियमः एषः, पाक्षिकनियमः इति कृत्वा यदि सात् इत्यस्य पाक्षिकरूपेण यदि च्वी प्रत्ययः भवति चेत् अग्नि भवति, चौच इति सूत्रेण तत्र दीर्घे अग्नि भवति इति रूपं भवति, अग्नि भवति इति रूपं भवति। पक्षद्वयमस्ति खलु, तत्र साति इति पाक्षिकमस्ति, वैकल्पिकमस्ति। तर्हि साति इत्यस्य अभावपक्षे तु किं भवति, साति इत्यस्य अभावपक्षे तत्र अग्नि भवति इति रूपं भवति। महाविभाषया वाक्यमपि तत्र कार्ष्णी किम्, एकनिमेषः, तत्र एवमस्ति, कार्ष्णी इति शब्दस्य किम् इति चिप्रत्ययः भवति, कार्ष्ण्यम् इति विषये वदति। कार्ष्ण्य इति किम् इति उक्तं, कार्ष्ण्य इति किमर्थम् उक्तम् इति, तत्र एकदेशेन शुक्ली भवति पटः, यत्र साकल्यार्थः नास्ति, साकल्यार्थः यत्र नास्ति तत्र तथा सात् प्रत्ययः न भवति। यदा एकदेशस्य किमपि भवति तत्र तु किं न भवति, सात् इति न भवति। यत्र साकल्यं भवति तत्रैव भवति। यदा एकदेशेन शुक्ली भवति पटः, एकदेशेन शुक्ली भवति पटः, तत्र एकदेशेन अर्थात् कश्चन पटविशेषः, तस्य एकदेशः, पूर्णं न, साकल्यं न, तत्र पूर्णं न, कश्चन भागः तस्य एकदेशः, न शुक्ली भवति। तर्हि तत्र किं भवति, तत्र साकल्यत्वं नास्ति इति कृत्वा तत्र किं न भवेत्, सात् इति न भवति। यत्र पूर्णं सम्पूर्णता भवति, साकल्यता भवति, कार्ष्ण्यं भवति, कृष्णता भवति, तत्रैव सात् इति भवति, अन्यत्र न भवेत् इति। तदर्थं तत्र कार्ष्णे इति दलस्य प्रयोगः कृतः। एकदेशेन शुक्ली भवति इति तत्र। अस्तु, अभिविधौ संपदा च इति अग्रिमं सूत्रम्। अभिविधौ संपदा च, तत्र संपदा कृभ्वस्तिभिश्च योगे सातिः वा स्यात् व्याप्तौ इति उक्तम्। तत्र एतस्य सूत्रस्य विवरणार्थम् अस्माभिः विभाषा इति अनुवर्तते, साति इति अनुवर्तते पूर्वसूत्रात्।
कृभ्वस्ति योगे इति तत्र अनुवर्तते तद्धिताः ज्ञाप् इत्यादि अभिविति इत्युक्ते व्याप्ति व्याप्ति अभिविति इत्युक्ते व्याप्ति तत्र व्याप्तौ इत्यर्थे तदेव तत्र उक्तं व्याप्तौ इत्यर्थे यदा व्याप्तिः यदा अभिविति अर्थः भवति तत्र किं भवति अभिव्याप्ति अर्थे गम्यमाने व्याप्तौ अर्थे गम्यमाने कृ भू अस् एतत् सर्वं पूर्ववत् कृभ्वु अस्ति योगे तथा समपूर्वक पद धातोः प्रयोगे संपद संपदा संपदा योगे समपूर्वक पद धातोः योगे संपद्यते इत्यनेन सह यदा तत्र इदानीं पर्यन्तम् अस्ति भू कृत इकृ इति एतेषां त्रयाणामेव प्रयोगे छि प्रत्ययः भवति स्म अथवा साति अत्र तु संपद्यते इत्यस्य प्रयोगे अपि भवति संपदा संपूर्वक पद धातु तस्य तेन सह तस्य योगे कृभ्वस्तिभिश्च योगे कृ भू अस्ति इति क्रियापदानां योगे सातिः वा स्यात् साति प्रत्ययः विकल्पेन भवति व्याप्तौ अभिवितौ अर्थात् तदहम् उक्तवान् अभिवितौ अभिव्याप्ति अर्थे गम्यमाने संपदा कृभ्वस्तिभिः च योगे किं भवति सातिः वा स्यात् इति पक्षे विकल्पनियमः वैकल्पिकः पक्षे कृभ्वस्ति योगे च्वि च्वि प्रत्ययः भवति पक्षे च्वि प्रत्ययः भवति इति अर्थः संपदा तु वाक्यमेव तत्र वाक्यमेव भवति तेन संपदा तु वाक्यमेव इति उक्तं तत्र संपदा योगे वाक्यम् उदाहरणं करोति संपदा योगे तु सातेः अभावे तत्र वाक्यमेव न भवति संपदा योगे तु सातेरभावे वाक्यमेव न तु च्वि तत्र पूर्णवाक्यमेव तत्र भवति किमस्ति तत्र वाक्यम् अग्निसात् संपद्यते इति एतयोः द्वयोः मध्ये कश्चन भेदः अपि अस्ति यत्र संपूर्णम् अर्थः यत्र भवति विकृतं भवति यत्किमपि भवति तत्र कार्ष्ण्यम् इति भवति तत्र सर्वावयवेषु केवलम् एक वस्तुनः किञ्चित् परिवर्तनं भवति सर्वावयव परिवर्तनं भवति तत्र वस्तुनः सर्वावयव परिवर्तनं भवति चेत् कार्ष्ण्यम् इत्युच्यते तत्र दत्तमस्ति पश्यतु एकवारं किञ्चित् अग्रे एकस्याः व्यक्तेः सर्वावयवावच्छेदेन अन्यथा भावः कार्ष्ण्यम् अर्थात् तस्य सर्वावयवस्यापि अवच्छेदः सर्वावयवच्छेदेन तत्र सर्वावयवस्यापि पूर्णतः परिवर्तनं भवति तर्हि कार्ष्ण्यम् इति वदति एकस्य व्यक्तेः बहूनां व्यक्तीनां किञ्चित् अवयवावच्छेदेन अन्यथात्वं तु अभिवितिः अर्थात् तत्र पश्यतु बहु व्यक्ति यदा शतघटाः भवन्ति तत्र शतघटेषु अपि कश्चन वर्णलेपः भवति पूर्णं न प्रत्येकघटं वर्णलेपनं न सर्वघटे किञ्चित् एकदेशस्य भवति तर्हि अभिविति इति भवति तदेव बहूनां व्यक्तीनां किञ्चित् अवयव अवच्छेदेन अन्यथा भावं किञ्चित् अन्यथा भावं करोति तर्हि अभिविति इति एकस्यैव पूर्णं परिवर्तनं करोति तर्हि परिच्छेदः तत् किं भवति साकल्येन इति भवति साकल्येन इत्युक्ते कार्ष्ण्यम् इत्यर्थः इति तत्र कार्ष्ण्यशब्दस्य अभिविति अर्थस्य च शब्दस्य च अर्थे कश्चन भेदः अस्ति तदेव तत्र वक्तुम् आचार्यः एकस्याः व्यक्तेः सर्वावयवावच्छेदेन एतद् एकस्याः व्यक्तेः सर्वावयवावच्छेदेन अन्यथा भावः कार्ष्ण्यम् बहूनां व्यक्तीनां
किंचित् अवयवावच्छेदेन अन्यथा भाव अन्यथात्वं तु अभिविधिः इति आचार्यः कार्ष्ण्यं तथा अभिविधि एतयोर्द्वयोर्मध्ये विवरणं कृतमस्ति इति एकवारम् अत्र चिन्तनीयमस्ति तावत्। तदनन्तरं सातिप्रत्यय अभावपक्षे कृभ्वस्ति योगे पूर्वेण च्वी संपदा योगे तु सातेरभावे वाक्यमेव न तु च्वी। कारण साति विषये तु च्वी न भवति। किमर्थं तत्र साक्षात् वाक्यमेव भवति, तत्र पुनः भिन्न किमपि न भवति, तत्र वाक्यमेव तिष्ठति। अर्थात् तस्य भिन्न किमपि प्रयोग एतद् एकवादम् एकपदी भवनम् इत्यादिकं न भवति। अथवा तत्र केवलं यत् पूर्वं वाक्यं यद् भवति, कारण तत्र च्वी न भवति खलु। कारण च्वी प्रत्ययस्य विधानं तु यत्र कृ भू अस् भवति चेदेव भवति। सम्पद् इत्यत्र सम्पद्यते इत्यत्र तु च्वी प्रत्ययः तु न भवति। तेन कारणेन तत्र तु यथा पूर्वं वाक्यमेव भवति इति आचार्यस्य कथनम्। कृभ्वस्ति योगे एव तद्विधानात् इत्यर्थः। अर्थात् च्वी प्रत्ययः कुत्र विहितमस्ति? च्वी प्रत्ययः केवलं कृभ्वस्ति योगे अस्ति, सम्पदा सह न भवति। समपूर्वक पद धातोः प्रयोगे च्वी प्रत्ययः न भवति, तद् स्मर्तव्यं। तत्र च्वी प्रत्ययः न भवति। उदाहरणं पश्यतु, तत्र यदा यदा अग्निसात् सम्पद्यते इति पूर्वमुक्तं तदेव अस्ति। अग्निसात् सम्पद्यते, तत्र अग्निसात् सम्पद्यते इत्यत्र अग्नि सम्पद्यते इति रूपं न भवति इति आशयः। तत्र अग्निसात् सम्पद्यते इत्येव तत्र किमस्ति तत्र किं तस्य अग्निः सम्पद्यते, अग्निः सम्पद्यते, कश्चन एकदेशः इत्यर्थः। रूपे भेदः नास्ति। तत्र पूर्वमेव अहम् उक्तवान्, अत्र अर्थः अभिविधिः अस्ति। पूर्वोक्त उदाहरणे तु साकल्यमासीत्, कार्ष्ण्यमासीत् इत्येव भेदः। रूपे तु भेदः नास्ति, केवलम् अग्निशब्दात् अग्निसात् सम्पद्यते इति अस्ति। अग्निसात् सम्पद्यते इति उदाहरणं। तत्र सम्पत् इत्यस्य योगस्य उदाहरणं। तर्हि अग्निः सम्पद्यते इति विग्रहवाक्यम्। अग्निः सम्पद्यते। तर्हि प्रक्रिया तु मया वक्तव्यं नास्ति, भवन्तः जानन्ति, पूर्वं वयं कृतवन्तः। सात् भवति, अन्यथा तु च्वी प्रत्ययः भवति चेत् च्वी प्रत्ययः अत्र तु न भवति, अग्निसात् भवति। अग्निसात् भवति इत्यनेन सह चेत् अग्निसात् भवति शस्त्रम्। यदि भवति इति भवति चेत् पाक्षिकरूपेण अग्नि भवति इति भवति, च्वी प्रत्ययः भवति। सात् नास्ति चेत् च्वी, सात् भवति चेत् अग्निसात् भवति, च्वी भवति चेत् अग्नि भवति, च्वी प्रत्ययः भवति चेत् अग्नि भवति इति रूपद्वयम्। साति प्रत्ययः भवति चेत् अग्निसात् भवति, भू अस्ति, कृभ्वु अस्ति योगे इति सूत्रेण च्वी, तर्हि अग्नि भवति इति रूपद्वयम्, पाक्षिकनियमः। एवमेवं जलं जलसात् सम्पद्यते, जली भवति, जलसात् भवति इत्यादि उदाहरणानि। जली भवति लवणम्, एवमस्ति खलु। जली भवति लवणं। यदा यदा वयं अजलं जलं भवति, अर्थात् लवणमस्ति, लवणं जले स्थापयति चेत् किं भवति? लवणं जले स्थापयति चेत् जली भवति, जलसात् भवति। तत्र पूर्णम् अभिविधिः भवति, तत्र जलसात् भवति। तदेव जलसात् सम्पद्यते इति अस्ति। जली भवति इति च्वी प्रत्ययः भवति। अर्थात् तत्र लवणं तत्र स्थापयति, किं भवति? तत् जलरूपेण परिणतः भवति, जलरूपेण परिणतः भवति, तदेव जली भवति इति वदति। तत्र एवमस्ति।
अस्तु तावदेव तत्र वक्तव्यमस्ति जलसात् सम्पद्यते जली भवति लवणम् एकस्याः व्यक्तेः सर्वावयवावच्छेदेन अन्यथा भावः कार्ष्ण्यम् बहूनां व्यक्तीनां किञ्चित् अवयवावच्छेदेन अन्यथात्वं भवति तदधीनवचने इति अग्रिमं सूत्रम् तदधीनवचने संपदा इति अनुवर्तते सातिः इति अनुवर्तते कृभ्वस्ति योगे इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकादित्यादिकं यथा तत् इति स्वामी सामान्यं दर्शयति साति इति विधीयते सातिः स्यात् कृभ्वस्तिः संपदा च योगे तदधीनवचने इति यदा तदधीनत्वं नाम स्वामी सामान्यं दर्शयति स्वामी विषवाजी प्रातिपदिकादित्यर्थः तदधीनवचने इत्युक्ते स्वामी सामान्य स्वामी विशेषवाची इति सामान्यं न विशेष स्वामी विशेषवाची प्रातिपदिकात् अधिकारे अर्थे गम्यमाने तदधीनं तद् इति स्वामी अधीनं नाम अधिकारः एतस्मिन् अर्थे इत्यर्थः तदधीने अर्थे तदधीने वचने स्वामी विशेषवाजी प्रातिपदिकात् किं भवति यदा अधिकारे अर्थे गम्यमाने अधिकारकथनं यत्र करोति तत्र कृभ्वस्ति तथा संपदयोगे साति प्रत्ययः भवति इत्यर्थः तत्र पश्यतु उदाहरणं राजसात् करोति इति उदाहरणं राजसात् करोति इति उदाहरणमस्ति राजसात् करोति इत्यस्य कः अर्थः भवति एवमस्ति तत्र सम्पद्यते इति तत्र राजाधीनं करोति इत्यर्थः पूर्वं राजाधीनं नास्ति तर्हि राजाधीनं करोति इति राजसात् करोति राजाधीनम् इत्यर्थः कृयोगे तत्र साति राजाधीनं करोति इत्यर्थे राजशब्दात् साति करोति इति अस्ति खलु साति तर्हि राजसात् करोति राजन् शब्दात् साति सात् नकारस्य लोपः राजसात् तावदेव राजसात् करोति राजाधीनं करोति इत्यर्थः पूर्वं राजाधीनं नासीत् तदनन्तरं राजाधीनं करोति इत्यर्थः राजसात् सम्पद्यते इत्यपि वक्तुं शक्यते राजसात् सम्पद्यते इत्यपि वक्तुं शक्यते राजाधीनं करोति इत्यर्थः देये त्राच इति अग्रिमं सूत्रम् इदानीं सः विषयः तत्र इदानीं त्रा इति तत्र प्रत्ययः विधीयते तदधीने इत्यर्थे देये त्रा स्यात् सातिश्च कृभ्वादि योगे इत्यर्थः अत्रापि पूर्वोक्तौ सूत्रात् तदधीनवचने इति अनुवर्तते अधिकारविषयः स्वामी अधिकारविषयः तदधीने तदधीनवचने अनुवर्तते संपदा इति अनुवर्तते संपदा इति अनुवर्तते सातिः इति अनुवर्तते कृभ्वस्ति योगे इति अनुवर्तते अन्य सर्वं यथा पूर्वं तदधीनवचने
संपदा सातिः कृभ्वस्ति योगे एते सर्वे अनुवृत्तिः तर्हि तदधीने इति स्वामी विशेष प्रातिपदिकात् अधिकारे अर्थे देये तत्र देयार्थे किं भवति यदि देयम् इत्युक्ते दातुं योग्यं वस्तु इत्यर्थः यदि देयं यद् देयं वस्तु यद् किमपि देयमस्ति दातुं योग्यमस्ति तद् यस्मै देयमस्ति तद् अधीनं करोति इत्यर्थे यत्किमपि एतस्मै देयमस्ति तद् निश्चितमस्ति तद् तस्य अधीनं करोति इत्यर्थे किं भवति तद्वाचकशब्दात् कृभ्वस्ति सम्पद्योगे त्रा इति भवति अन्यथा साति इति भवति यदा पश्यतु तत्र तदेव तदधीने देये त्रा स्यात् सातिश्च कृपादियोगे इति अस्ति यदा यदा विप्राधीनं देयं करोति किमपि विप्राय देयं तद् निश्चितमस्ति पूर्वं तद् तस्मै ददाति तस्य अधीनं करोति इत्यर्थे विप्राधीनं देयं करोति इति अस्ति तत्र अर्थात् तस्मै देयं दातुं योग्यमस्ति तदा निश्चितमस्ति तादृशवस्तु ब्राह्मणाय ददाति अथवा तदधीनं करोति यदा उदाहरणम् अहं कस्मैश्चित् एक कार् दातुम् इच्छामि तर्हि तस्य कृते तस्य न भवतां कृते न कवितायाः महान् आनन्दः जातः तर्हि अहम् उदाहरणम् उक्तवान् तर्हि एवमस्ति तत्र तस्य किमपि तत्र किं भवति तस्य व्यवहारः भवति खलु तस्य प्रमाणपत्राणि सर्वं तस्य कृते करोति इति तदधीनं करोति इत्यर्थः भूमिः वा भवतु वस्तु वा भवतु यत्किमपि वा भवतु तदेकस्मै दातव्यमिति निश्चितं तत् तस्मै ददाति इत्यर्थः तदेव विप्राधीनं देयं करोति इति विप्राधीनं देयं करोति इति अस्ति तर्हि तत्र पश्यतु तत् एकं विप्राधीनं देयं करोति इत्यर्थे तत्र किं भवति त्रा इति प्रत्ययः भवति त्रा तर्हि विप्रशब्दात् यस्मै ददाति यस्मै यस्य अधीनं करोति तत् विप्रः तर्हि विप्रत्रा करोति इति प्रयोगः विप्रत्रा करोति इति संपद्यते इति भवति चेत् विप्रत्रा संपद्यते पक्षे विप्रसात् करोति साति अपि भवति खलु विप्रसात् करोति तत्र देय इति किमर्थमस्ति देयम् इति किमर्थं भवति तत्र प्रत्युदाहरणं तत्र दर्शयति प्रत्युदाहरणमस्ति तत्र किं देय इति किं राजसात् भवति राष्ट्रम् इति उक्तम् राजसात् भवति राष्ट्रम् इति तत्र किमस्ति तत्र तथा देयं किमपि नास्ति तत्र त्रा न भवति तद् राजसात् इति तद् तत्रैव अस्ति तद् तस्यैव अस्ति इति कृत्वा तत्र किं नास्ति तत्र एवं देयं वस्तु इति विषयः नास्ति तत्र तेन कारणेन राष्ट्रं तु राजसात् भवति तत्र राजाधीनं भवति राष्ट्रं तत्र देयमिति किमपि नास्ति तत्र तादृश एकः अपरस्मै ददाति इति नास्ति तत्र राजाधीनमेव अस्ति राष्ट्रं तु राजाधीनमेव अस्ति तत्र दातुं योग्यं किमपि ददाति तस्मै राज्ञे इति तथा किमपि नास्ति तत्र तादृशः अर्थः नास्ति तत्र तेन कारणेन तादृशवाक्येषु न भवति एतत् राजसात् तत्र त्रा न भवति देव मनुष्य पुरुष पुरुमर्तेभ्यः द्वितीया सप्तम्योर्बहुलम् इति अग्रिमं सूत्रम् देव मनुष्य पुरुष पुरुमर्तेभ्यः
द्वितीया सप्तम्योर्बहुलम्। पश्यामि इदानीम् एषः विषयः तद् चिप्रत्ययविषयः सामान्यतः समाप्तः। इदानीं किञ्चित् अग्रे विभक्तिविषये अग्रे अस्ति। एभ्यः एभ्यः इत्युक्ते एतेभ्यः शब्देभ्यः देव मनुष्य पुरुष पुरु मर्त्य एतेभ्यः इत्येतेभ्यः इत्यर्थः। एतेभ्यः द्वितीयान्तेभ्यः सप्तम्यन्तेभ्यश्च द्वितीयार्थे सप्तम्यर्थे च त्रा प्रत्ययः स्यात्। यदा उदाहरणं देवं वन्दे इत्यर्थे देवं वन्दे इत्यर्थे देवत्रा वन्दे इति प्रयोगः। देवत्रा इति प्रयोगः। देवे रमे इत्यर्थे देवत्रा रमे इति भवति सप्तम्यर्थे। सप्तम्यर्थे त्रा इति भवति देवत्रा एवं देवत्रा देवत्रा वन्दे इति देवशब्दः इत्युक्ते तत्र देवत्रा इति देवान् वन्दे इति अस्ति। देवान् वन्दे तर्हि देवान् देवं यत्किमपि देवान् वन्दे देवं वन्दे तर्हि तत्र द्वितीयार्थे अं प्रत्ययः वा शस् प्रत्ययस्य स्थाने किं भवति त्रा भवति। तर्हि देवत्रा वन्दे इति प्रयोगः भवति। देवत्रा वन्दे देवे रमे अथवा देवेषु रमे बहुवचने च देवेषु रमे इत्यर्थे सप्तम्यर्थे देवत्रा रमे इति प्रयोगः भवति। देवत्रा रमे इति प्रयोगः भवति। तत्र बहुलमस्ति बहुलग्रहणमस्ति तस्मात् अन्यत्रापि भवति। केवलं बहुत्र इति प्रयोगः भवति इति कृत्वा केवलं द्वितीया सप्तम्योरेव भवति इति नास्ति अन्यत्रापि भवति इति तत्र उक्तं। तत्र बहुलग्रहणमस्ति तेन किं भवति त्रा इति अन्यत्रापि भवितुम् अर्हति। अन्यशब्देभ्यः अपि एतद् भवितुम् अर्हति। अर्थात् देव मनुष्य पुरुष पुरुमर्तेभ्यः इति विहाय अन्येभ्यः शब्देभ्यः अपि तत्र भवितुम् अर्हति इति बहुलोक्तेन अन्यत्रापि ग्रहणम् इति। यदा तत्र एतस्य उदाहरणं मनुष्यत्रा पुरुषत्रा पुरुत्रा इत्यादि उदाहरणानि भवन्ति। तत्र मर्त्यत्रा इत्यादि। बहुत्रा जीवितः मनः बहुशब्दादपि तत्र त्रा भवति। यत्र किमस्ति बहुत्रा जीवतः मनः बहुत्रा रमते। यः जीवति तस्य मनः बहुशः बहुत्र भिन्न भिन्न स्थानेषु बहुत्रा जीवतः मनः किं भवति रमते इति करणीयं भवति। तत्र क्रियापदं नास्ति। बहुत्रा जीवतः मनः रमते। यः जीव प्राणी अस्ति तस्य मनः सर्वत्र बहुशः बहुत्र किं भवति रमते इति बहुत्रा इति। सूत्रे तत्र पुरु इति शब्दः अस्ति। सूत्रे पुरु इति शब्दः अस्ति। अन्य सर्वे परिच्छेदाः शब्दाः देव मनुष्य पुरु। अत्र पुरु शब्दस्य बहु इत्यर्थः। तदेव तत्र मनोरमायाम् उक्तमस्ति। पश्यतु पुरुशब्दः बहुलपर्यायः इति पुरुत्रा इति पुरुत्रा इति यद् भवति पुरुशब्दस्य बहु इत्यर्थः बहुशः बहुलपर्यायः बाहुल्यं दर्शयति। अन्यत्रापि इति देवादिभ्यो अन्यत्रापि इत्यर्थः बहुत्रा जीवतो मनः। जीवतः जन्तोः मनः बहुषु विषयेषु गच्छति बहून् व्याप्नोति इत्यर्थः। तस्य वाक्यस्य किं जीवतो मनः बहुत्रा जीवतो मनः इत्यस्य वाक्यस्य कः अर्थः? जीवतः जन्तोः मनः बहुषु विषयेषु गच्छति इति सप्तमी, बहून् व्याप्नोति इति द्वितीया।
बहून् व्याप्नोति इति द्वितीय इति तस्य अर्थः। बहून् व्याप्नोति इति अर्थः। इदानीं